नमस्ते वार्ता संस्कृतं प्रति स्वागतम्। इयमत्र दुर्गा आदौ प्रमुखाः वार्ताः। News headlines brought to you by KMCT Group of Institutions. सावर्य बसन्तस्य वदं पादकान्वेषणगणम् अन्विष्यति। युवत्याः परिवारस्य साक्ष्यांशः अङ्कयिष्यति। इस्लामिकधर्मस्वीकरणाय विमुखता इति हेतुना आसीत् निधनं। पादकी दसरुल अनम् उस्बैक् रक्षकबन्धने। ഛത്തീസ്ഗഡ് राज्ये कांग्रेस दलाय प्रातिकूल्यता। अंगारा मध्यवधिक्रामाभ्योगे कांग्रेस राज्य कोषाध्यक्षः रामगोपाल अगरवाल निबद्धः। चोरसङ्घात कांग्रेस दलाय कोटिरूप्यकाणि अवाप्तानि इति निरीक्षणम्। डोनाल्ड ट्रम्प उपरि वध आखायतम्। इरान् प्रयत्नं स्थिरीकृतः। इस्रायेल् जागृतिक्षेत्रसूचना अमेरिकायै अदात्। मौनं पालयति अमेरिका सर्वकारः। वार्ताः विस्तरेण। भारतीयसंस्कृतेः सम्पादनाय प्रयत्नम् आचरन्ति केचन अमेरिका युवकाः। न केवलं सामान्यजनाः सन्ति एते। साङ्केतिकमेखलादिषु पठन्तः छात्राः तथा कार्यरताः युवकाः सन्ति। संस्कृतपठनाय प्रयत्नं कुर्वन्ति। कार्यसिद्धये प्रयत्नं कुर्वन् संस्कृत नेट्वर्क् आफ् यङ्ग् प्रोफेशनल्स् नामकसङ्घे नासायाः शास्त्रकाराः च अन्तर्भवन्ति। विविध साङ्केतिक मेखलासु कार्यरताः तथा छात्राः अवकाशदिनानि संस्कृतपठनाय व्ययीकुर्वन्ति। नासायाः शास्त्रज्ञादि अनेकाः भारतीयसंस्कृतिम् अवबोधनाय प्रयतन्ते। SYNP नामकसङ्घटना संस्कृतप्रचारणाय प्रवर्तयति। कैम्पस् संस्कृत नेट्वर्क् नाम्ना कलालयछात्राः च सङ्घाटनस्य अङ्गभूताः भवन्ति। संस्कृतश्लोकान् भारतीय आचार अनुष्ठानानि च सम्पठ्य संस्कृते भाषणाय प्राप्ताः भवन्ति एते। अमेरिकायाः 14 राज्येभ्यः सम्मिलिताः 50 मिताः युवतीयुवकाः सङ्घटनायाः कार्यकर्तारः सन्ति। संस्कृतप्रचारणाय देहलीं केन्द्रीकृत्य प्रवर्तयन् संस्कृतभारती एतेभ्यः वर्गाः सङ्घाटयन्ति। जालपुटसुविधाद्वारा साक्षात् च प्रचलनकक्षासु छात्राः सकुतूहलं भागं गृह्णन्ति। शताधिकाः संस्कृतकुतुकिनः युवकाः वर्गेषु भागभाजः सन्तीति संस्कृतभारत्याः अमेरिकायाः प्रवर्तकाः दर्शयन्ति। शिकागो, वाशिङ्ग्टन् DC प्रभृतिषु नगरेषु संस्कृतपठनम् अधिकं प्रचलन्ति। IT मेखलादिषु उद्योगस्थाः कैरलीयकाः संस्कृतप्रचारणाय उद्युक्ताः सन्ति। संस्कृतभारत्याः शिक्षणात् परम् अस्ति एते अवकाशदिनेषु संस्कृतप्रचारणाय प्रयत्नं कुर्वन्ति। केरलीयादि नैके संस्कृतप्रेमिणः अमेरिकायां जनिं प्राप्तवन्तः अमेरिकीयपौराः सन्ति। पारिवारिकानां निबन्धनाहेतुना संस्कृतभाषापठनं प्रारब्धाः एते संस्कृत्याः गरिमाम् अवबुद्ध्य स्वयं संस्कृतकार्यार्थम् अग्रे गच्छन्तः सन्ति। वार्तादलं जनम्। US राष्ट्रपतिं डोनाल्ड ट्रम्पं वधाय इरान् यतते इति इस्रायेल् इरानस्य गूढचिन्तनं सम्बद्ध्य जागृतिक्षेत्रं सूचना इस्रायेल् US राष्ट्राय अदात्। घटनायाम् अमेरिका औद्योगिकप्रतिकरणं न आचरत्। इरान् ट्रम्पस्य हत्यां कर्तुं चिन्तनायाम् अस्ति इति सूचना पूर्वमेव प्रकाशितमासीत्। पश्चात् ह्यः इरानस्य आक्रमणसम्बन्धि इण्टेलिजेन्स् सूचनाः इस्रायेल् राष्ट्रेण अमेरिकां दत्तमासीत्। गतदिने तुर्कीदेशे माध्यमसमूहान् सम्बोधयन् ट्रम्पः इरानस्य हिट्लिस्ट् मध्ये सः प्रथमः इति प्रस्तावनाम् अकरोत्। इस्रायेल् इण्टेलिजेन्स् सूचनाः प्राप्तः इति विषयं प्रति अमेरिकायाः आधिकारिकप्रतिकरणं न सूचितमस्ति। ट्रम्पस्य हत्यां कर्तुम् इरानस्य नयम् अमेरिकया सह सङ्घर्षं वर्धयिष्यति। इरानेन सह गोलिकास्त्रस्थगनधारणा अमेरिका इस्रायेल् बन्धस्य क्षतिः अभवत्। अमेरिकायाः साहाय्यं विना इरानं विरुद्धं युद्धं कर्तुं सज्जतानिमित्तम् इस्रायेल् स्वसैन्यं प्रति निर्देशमदात्। इस्रायेलेन दत्तविवराणि अमेरिकया अतीव गौरवपूर्णं परिगण्यते इत्यस्ति बहिरागतसूचनाः।
വാർത്താദളം ജനം. भारत न्यूजीलैण्ड व्यापारधारणायाः सञ्चालनात् परं भारतं प्रति 57% पण्यायः विमुक्तं भवति इति न्यूजीलैण्ड प्रधानमन्त्री क्रिस्टोफर लक्सन. धारणा प्राबल्ये समागच्छन् दिनात् आयन्यूनता सफलं भवति. प्रधानमन्त्री नरेन्द्रमोदी न्यूजीलैण्ड सन्दर्शनाय सिद्धो जाता वेलायाम् अस्ति निर्णायक प्रख्यापनम्. गत एप्रिल् मासे आसीत् इण्डिया न्यूजीलैण्ड वाणिज्यधारणा नवदेहल्यां हस्ताक्षरमकरोत्. भारतस्य वाणिज्यमन्त्री पीयूष गोयलः न्यूजीलैण्ड राष्ट्रस्य वाणिज्यमन्त्रिः टॉट् मैक्ले च मिलित्वा आसीत् धारणायां हस्ताक्षरमकरोत्. वाणिज्यधारणा उभयोः राष्ट्रयोः विधानसभायाः अंगीकारस्य पश्चादेव कार्यान्वितं भविष्यति. वाणिज्यधारणा यदा कार्यान्वितं भविष्यति तद्दिनादारभ्य भारतं प्रति निर्यातस्य 57% विदेशविक्रय आयाकरस्य विमुक्तिः भवति इति न्यूजीलैण्ड प्रधानमन्त्री क्रिस्टोफर लक्सन सामूह्यमाध्यमे अलिखत्. प्रधानमन्त्री नरेन्द्रमोदी न्यूजीलैण्ड देशं प्रति निर्धारितसन्दर्शनात् पूर्वमेव एषः महत्त्वपूर्णनिर्णयः. वार्तादलं जनम्. प्रधानमन्त्रीं दर्शनाय स्वराष्ट्रे जनाः समागच्छन्ति, किन्तु विदेशसहस्रशाः भारतीयप्रधानमन्त्रीं प्रतीक्षन्तः सन्ति. गतदिने मेल्बर्न् महती कार्यक्रमः साक्ष्यं समहत्. ഓസ്ട്രേലിയയാം ഭാരതസ്യ ഗരിമാം സംവർദ്ധ്യ പ്രധാനസേവകായ ഹൃദ്യം സ്വാഗതീകരണം അവാപ്തം. ഭാരതീയാനാം ഹൃദയാർജിത ദൃശ്യാനി പശ്യാമ. नरेन्द्रमोदी मिलति मेल्बर्न्. वास्तविकतया भारतम् इति विकारस्य अधः एकीकृतजनानां नाडीस्पन्दनस्य साक्ष्यम् अवहन् मेल्बर्न्. नरेन्द्रमोदीं स्वागतीकरणसमये सदस्यानां रोमाञ्चः उदग्रः अभवत्. प्रियमित्रम् आलिङ्गनं कृत्वा स्वागतम् अकरोत् ऑस्ट्रेलियायाः प्रधानमन्त्रिः. सम्भाषणार्थम् उपरि आगत नरेन्द्रमोदिः सदस्यानां करताडनेन हेतुना आरम्भं कर्तुमपि क्लेशः अनुभूतवान्. उत्सुकतापूर्वकं तस्य वचनं प्रतीक्षमाणान् सदस्यान् चतुर्भिः भारतीय भाषाभिः मोदिः अभिसम्बोधनम् अकरोत्. ऑस्ट्रेलियन् प्रधानमन्त्री एंटनी अल्बनीस् इत्यादयेन उपस्थितेभ्यः समारोहे भारतस्य सामर्थ्यं प्रदर्शितम् ऑपरेशन सिन्दूर इत्यादीनां परामर्शम् अकरोत्. आपने ऑपरेशन सिंदूर के दौरान भारतस्य सीमात् सहस्रयोजनादूरे मेल्बर्नस्य क्रीडाङ्गणे यद् श्रुतमस्ति तद् न केवलं करताडनं. विश्वस्य पुरतः ऊर्ध्वं स्थितस्य नवभारतस्य आत्मविश्वासमस्ति. वार्तादलं जनम्. 37तमवर्षस्य ओलिम्पिक्स् कार्यक्रमे आतिथ्यं कर्तुं भारतं सिद्धतां करोति इति प्रधानमन्त्री नरेन्द्रमोदी अवोचत्. 30तमवर्षस्य कॉमन्वेल्त् मत्सराणि भारते भविष्यति. विविधमत्सरकार्यक्रमः भारते भविष्यति इत्यपि सः अवोचत्. मेल्बर्न् कन्दुकक्रीडाङ्गणं सन्दर्शनं कृत्वा भाषमाणः आसीत् नरेन्द्रमोदी. चरित्रप्रसिद्ध मेल्बर्न् क्रीडाङ्गणे ऑस्ट्रेलियायाः पूर्वतन कैप्टन स्टीव वोह्, प्रधानमन्त्री एंटनी अल्बनीस् एतयोः साकं नरेन्द्रमोदी आगतः आसीत्. कन्दुकक्रीडापरिशीलनं क्रीडमाणैः छात्रैः साकं प्रधानमन्त्री सम्भाषणमकरोत्. षट्त्रिंशत्तमवर्षस्य ओलिम्पिक्स् कार्यक्रमे आतिथ्यं कर्तुं भारतं सिद्धतां करोति इति प्रधानमन्त्री नरेन्द्रमोदी अवोचत्. 37तमवर्षस्य कॉमन्वेल्त् मत्सराणि भारते भविष्यति. विविधमत्सरकार्यक्रमाः भारते भविष्यति इत्यपि सः अवोचत्. मेल्बर्न् कन्दुकक्रीडाङ्गणं सन्दर्शनं कृत्वा भाषमाणः आसीत् नरेन्द्रमोदी. 2030 में भारत कॉमनवेल्थ गेम्स की मेजबानी करने जा रहा है और जैसा मेरे मित्र ने बताया हम 2036 में ओलंपिक्स भारत में आयोजित करने का भी प्रयास कर रहे हैं. 2032 में ब्रिस्बेन ओलंपिक्स होस्ट करेगा. इन ग्लोबल इवेंट्स को आयोजित करने के लिए मेगा स्केल पर स्पोर्ट्स इंफ्रास्ट्रक्चर तैयार किया जाएगा. यानी आने वाले वर्षों में हमें एक दूसरे से सीखने के, एक दूसरे के साथ मिलकर काम करने के अनेक नए अवसर प्राप्त होंगे. ऑस्ट्रेलिया प्रधानमन्त्री एंटनी अल्बनीस् प्रधानमन्त्रिणे नरेन्द्रमोदिने कन्दुकक्रीडायाः बैट् समर्पितवान् अस्ति. इंडिया ऑस्ट्रेलिया क्रीडा सहकरणस्य समारम्भः सञ्जातः इत्यपि एंटनी अल्बनीस् अवोचत्. And with India hosting the 2030 Commonwealth Games, Australia hosting the 2032 Olympics, and India bidding for the 2036 Olympics, which
I'm certain Australia will support. There is a decade of opportunity ahead of us for more friendly rivalry, serious contests and increased cooperation right across the board. मत्सरक्रीडारङ्गे ऑस्ट्रेलियायाः प्रागल्भ्यं भारतसहकरणेन निर्णायकघटकं भविष्यति इति चिन्तयति वार्तादलं जनम् वार्तासंस्कृतम् अत्र सम्बध्यते अग्रिमवार्तासंस्कृतं श्वः सायं पादोन पञ्चवादने अधिकवार्तानां दृश्यानां कृते जनन् TV.com सन्दृश्यतां शुभं भूयात्।